इयम् आकाशवाणी सम्प्रति वार्ताः श्रूयन्ताम्। प्रवाचकः नरेन्द्रदत्त सेमवालः। आदौ मुख्यवार्ताः। जनसम्मर्दस्य प्रबन्धनाय देशस्य 6 रेलस्थानकेषु रेलविभागः स्थायि प्रतीक्षाक्षेत्राणि स्थापयिष्यति। भारतेन 10 टन भारमितं प्राणोदकमिश्रकं विकसितम् इत्यकथयत् भारतीयान्तरिक्षानुसन्धान संघटनम्। वित्तमन्त्रिणा निर्मला सीतारमण इत्यनया अद्य मुम्बय्यां सूक्ष्म लघु मध्यमोद्यमानां कृते म्यूचुअल क्रेडिट गारंटी इत्येषा योजना समारब्धा। अनया योजनया प्रतिभूतिं विना उपकरणानां क्रयणाय सूक्ष्म लघु मध्यमोद्यमानां कृते 100 कोटिरूप्यकाणां ऋणसौविध्यं प्रदास्यते। कतर देशस्य आमिर शेख तमीम बिन हमद अल थानी इत्येषः अद्यारभ्य भारतस्य 2 दिवसीयायां राजकीय यात्रायाम् आगमिष्यति। विमेन्स प्रीमियर लीग इति क्रिकेट क्रीडाद्वन्द्वे अद्य सायंकाले देहली कैपिटल्स दलं रॉयल चैलेंजर्स बेंगलुरु दलं सम्मुखीकरिष्यति। अथ वार्ताः विस्तरेण। जनसम्मर्दस्य प्रबन्धनाय देशस्य 6 रेलस्थानकेषु रेलविभागः स्थायि प्रतीक्षाक्षेत्राणि स्थापयिष्यति। रेलमन्त्रालयः प्रोक्तवान् यत् अतिव्यस्तकालावधौ जनसम्मर्दस्य प्रबन्धनाय अयं निर्णयः स्वीकृतः अस्ति। रेलविभागः जनसम्मर्दानां निरीक्षणाय उन्नतप्रौद्योगिक्याः अपि उपयोगं करिष्यति। यात्रिणां सौविध्यं सुगमयात्रां च निरीक्षितुं दिल्ल्याः सर्वेषु रेलस्थानकेषु विशिष्टाभियानम् अपि चालयिष्यते। अभियानावधौ रेलविभागः यात्रिणाम्, आपणिकानाम्, आरक्षकानां, भारवाहकानां च प्रतिक्रियां ज्ञास्यति। यात्रिणां सुगमयात्रां सुनिश्चेतुम् अग्रिमसप्ताहं यावत् नवदिल्ली रेलस्थानके सायं 4 वादनतः रात्रौ 11 वादनपर्यन्तं प्लेटफॉर्म टिकट इति न प्रदास्यते। संगमे पवित्रं स्नानं कृत्वा भक्तानां गृह प्रत्यागमनाय प्रयागराजस्य विभिन्न स्थानकेभ्यः आहत्य 38,30 विशेष रेलयानानि प्रचालितानि सन्ति। रेलविभागेन कथितं यत् एतेषु रेलयानेषु 18 लक्षाधिक यात्रिणः यात्रां कृतवन्तः। एकस्य प्रमुख प्रौद्योगिक्यस्य आविष्कारस्य अन्तर्गतं भारतेन सॉलिड रॉकेट मोटर्स इत्यस्य कृते विश्वस्य बृहत्तमं 10 टन भारमितं प्राणोदकमिश्रकं विकसितम् अस्ति। एतत् मिश्रकं भारतीयान्तरिक्षानुसन्धान संघटनस्य सतीश धवन अंतरिक्षकेन्द्रेण बेंगलुरु नगरे केन्द्रीय विनिर्माण प्रौद्योगिकी संस्थानस्य सहयोगेन विनिर्मितम् अस्ति। मिश्रकस्य भारः 50,100 टन मितः वर्तते। एवञ्च एतत् मिश्रकं 7.8 मीटर परिमितं यावत् उन्नतम् अस्ति। सहैव एतत् 4.5 मीटर मितं यावत् दीर्घं, 3.3 मीटर मितं यावत् विस्तृतं वर्तते। भारतीयान्तरिक्षानुसन्धान संघटन कारणेन पुनः एकदा अस्माकं देशः गौरवास्पदं क्षणम् अवाप्नोत्। 10 टन मितस्य ऊर्ध्वाधर मिश्रकस्य उत्पादनं भारतस्य वर्धमान प्रौद्योगिक्याः, कुशलतायाः, आत्मनिर्भरतायाः, नवाचारस्य च प्रतिबद्धतायाः प्रमाणं वर्तते। वित्तमन्त्रिणा निर्मला सीतारमण इत्यनया अद्य मुम्बय्यां सूक्ष्म लघु मध्यमोद्यमानां कृते म्यूचुअल क्रेडिट गारंटी इत्येषा योजना समारब्धा। अनया योजनया प्रतिभूतिं विना उपकरणानां क्रयणाय सूक्ष्म लघु मध्यमोद्यमानां कृते 100 कोटिरूप्यकाणां ऋणसौविध्यं प्रदास्यते। वित्तमन्त्रिणा प्रोक्तं यत् अनेन सूक्ष्म लघु मध्यमोद्यमक्षेत्रे वृद्धिः भविष्यति। मन्त्रिवर्या प्रोक्तवती यत् भारते अधुना एतादृशं वातावरणम् अस्ति यत्र निवेशेन उत्तमपरिणामाः लभ्यन्ते। सा अकथयत् यत् सर्वकारः अनुकूलनीतिभिः रक्षाविनिर्माणक्षेत्रस्य समर्थनम् अकरोत्। अस्य परिणामे भारतस्य रक्षानिर्यातः 24,000 कोटिरूप्यकाणां सञ्जातः अस्ति। अपि च महाराष्ट्रं रक्षानिर्माणस्य केन्द्रत्वेन विकसितं भविष्यति इत्यपि सा अकथयत्। कतर देशस्य आमिर शेख तमीम बिन हमद अल थानी इत्येषः अद्यारभ्य भारतस्य 2 दिवसीयायां राजकीय यात्रायाम् आगमिष्यति। यात्रावधौ शेख तमीमः प्रधानमन्त्रिणा नरेन्द्रमोदिना सह वार्तां विधास्यति। तेन सह मन्त्रिणः, वरिष्ठाधिकारिणः, एकं व्यापारिक प्रतिनिधिमण्डलं च समेत्य एकम् उच्चस्तरीय प्रतिनिधिमण्डलम् अपि भविष्यति। विदेशमन्त्रालयेन एकस्मिन् वक्तव्ये प्रोक्तं यत् आमिर शेखस्य इयं यात्रा वर्धमानं परस्परसहयोगं समधिक गतिं प्रदास्यति।
विदेश मंत्रालयः प्रोक्तवान् यत् वर्तमान वर्षेषु व्यापार, निवेशोर्जा, प्रौद्योगिकी, संस्कृति, जनसंपर्क सम्बद्धेषु क्षेत्रेषु द्वयोः देशयोर्मध्ये पारस्परिक सम्बन्धाः सुदृढाः अभवन्। संस्कृत वार्तायाः संस्करणम् इदानीम् आकाशवाणीतः प्रसार्यते। सममेव अयं कार्यक्रमः आकाशवाण्याः अन्तर्जालपटले www.newsonair.gov.in इत्यत्र अथ न्यूज ऑन एआईआर इति चलदूरभाषीय तन्त्रांशे अपि उपलब्धो भविष्यति। सम्प्रति महाकुम्भवार्ताः। लखनऊ नगरात् चिकनकारी इत्याख्या वस्त्रनिर्माण शैली, कन्नौज नगरात् सुगन्धित द्रव्याणि, फिरोजाबादतः काचक्रीडनकानि, रायबरेली नगरात् काष्ठकर्म, अन्य हस्तशिल्पोत्पादाः च अभ्यागतेभ्यः प्रमुखाकर्षणाः सन्ति। आकाशवाण्या सह वार्तावधौ हमीरपुरस्य एकः आपणिकः मोन्टी ओडीओपी प्रदर्शन्यां विक्रीतानां हस्तनिर्मितानां पादत्राणानां विशिष्टताम् उद्घाटितवान्। तत्रैव मथुरायाः उर्मिला शर्मा उक्तवती यत् प्रदर्शन्यां भगवतः श्रीकृष्णस्य विक्रीतानि आभूषणानि, वस्त्राणि च नगरस्य संस्कृतिं प्रतिबिम्बयन्ति। अभ्यागताः ओडीओपी स्थले अपि स्मरणीय समयं यापयन्ति। आकाशवाण्या सह वार्तासमये अनुग्रहः सिंहः उक्तवान् यत् इयं प्रदर्शनी महाकुम्भमेलकस्य आनन्दानुभवं प्रशंसयति। एकः जनपदः एकोत्पादः इति उपक्रमः सूक्ष्मलघु मध्यमोद्यमं, स्थानीयार्थव्यवस्थां च संवर्धयितुम् अभूतपूर्व प्रयासो वर्तते। महाकुम्भः न केवलम् आध्यात्मिकं, सांस्कृतिकं च परिचयं सुदृढीकरोति, अपितु उद्यमिभ्यः एकः विशाल मञ्चः अपि सञ्जातः। संस्कृतवार्ताकक्षतः ऋचा झा। परीक्षा पे चर्चा इत्यस्य सप्तमे भागे मुष्टिक्रीडिका ओलंपिक पदक विजेत्री मैरीकॉम, पैरालंपिक स्वर्ण पदक विजेत्री लक्ष्यभेदिका अवनिलेखरा, भारतीय बैडमिंटन क्रीडकः सुहास ललिनाकेरे यतिराजः च परीक्षाभयं निवारयितुं स्वकीयानुभावान् प्रस्तुवन्। बैडमिंटन क्रीडकः सुहास लालिनकेरे यतिराजः रुचिपूर्ण गतिविधेः आयोजनम् अकरोत्, जीवनात् नकारात्मक भावान् च दूरीकर्तुम् उपायान् प्रस्तुतम् अकरोत्। भारतीय लक्ष्यभेदिका अवनिलेखरा छात्रान् अकथयत् यत् यदि ते पूर्णध्यानेन दैनिकाध्ययनं करिष्यन्ति तर्हि ते नित्यसूचनाभिः अद्यतनं भवितुं शक्नुवन्ति। सा प्रोक्तवती यत् श्वासोच्छ्वासस्य अनेके व्यायामाः सन्ति यान् विधाय परीक्षावधौ हृदयगतिं शान्तं कर्तुं साहाय्यमवाप्तुं शक्नुमः। अगर आप रोज 1 घंटा पढ़ाई कर रहे हो, पूरा फोकस के साथ करोगे तो आई थिंक आपको वो ज्यादा दिमाग में रहेगा। ब्रीदिंग एक्सरसाइजेज होती हैं, अगर आप वो करते हो तो आपका ना जो हार्ट रेट है वो भी थोड़ी काम होती है और आप एक चीज पे ध्यान दे पाते हो। परीक्षा पे चर्चा इति प्रकरणस्य दृश्य संवाद सन्देशं प्रस्तुवन् प्रधानमन्त्री नरेन्द्र मोदी अवदत् यत् देशस्य क्रीडकाः स्वस्य स्थितिस्थापकतया, एकाग्रतया, विजयमनोवृत्त्या च जनान् प्रेरयन्ति। भारतस्य चलदूरभाषनिर्यातः जनवरी मासे 40.1% संवर्ध्य 25,000,000,000 शीर्षस्तरम् अध्यगच्छत्। इयम् उल्लेखनीया वृद्धि एप्पल, सैमसंग इति चलदूरभाषनिर्मातृभ्यां समधिगतां याभ्यां भारतनिर्मितानां चलदूरभाषाणां विदेशनिर्याते वृद्धि आनीता। वर्तमाने वित्तवर्षे अप्रैल मासादारभ्य जनवरी मासं यावत् दूरभाषनिर्यातः 55,00,000,000,000 शिखरं प्राप्नोत्, यः विगतवर्षस्य समानावधौ 20,199,000,000,000 आसीत्। विमेन्स प्रीमियर लीग इति क्रिकेट क्रीडा द्वन्द्वे अद्य सायंकाले वडोदराया कोटाम्बी क्रीडाङ्गणे देहली कैपिटल्स दलं रॉयल चैलेंजर्स बेंगलुरु दलं सम्मुखी करिष्यति। इयं स्पर्धा सायं 7:30 समारप्स्यते। इति वार्ताः।